श्री शनिस्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छाया गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः। उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव। केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं। दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छाया गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः। उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्।
संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहोग्रः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीत्यकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदायेते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहोग्रः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीत्यकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदायेते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः
एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव
केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायम् यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायम् यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्
प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायीमस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायीमस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः
प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायिते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायिते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो
राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहूनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहोग्रः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहूनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहोग्रः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं
दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे
जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियम् पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियम् पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्
एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा
केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः।